अवानुजानमवशिष्यम् अवपश्चातातम् अवपुरस्तातम् अवोत्तरातातम् अवदक्षिणातातम् अवचोर्ध्वातातम् अवाधरातातम् सर्वतो मां पाहि पाहि समन्तातम् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं कैलयमेष्यति सर्वं जगदिदं कैप्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम्